श्री गणेशाय नमः। अथ श्री नारायण कवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या भुभुजे श्रियम्। भगवस्तन्ममाख्याहि वर्म नारायणात्मकम् तथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासु मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्निह्यद्भय आगते पादयोर्जानुरोरुर्वोरुदरे हृत्योरसि मुखी शिरस्यानुपूर्वात् ओंकारादिनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षर विद्यया प्रणवादयकारान्ता मङ्गुल्यङ्गुष्टपर्वसु। न्यसेद्ध्रियम् ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रूर्मध्ये णकारं शिखया दिशेत्। विकारं नेतयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विधिध्यानं मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे धरादिचर्मासि गदेषु चापा पाषाण्डधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्समूर्तिर्यादोर्गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायापटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वट्व्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयूथपारिः विमुञ्चतु यस्य महाट्टहासं दिशो विनेदुर्न्यपतस्य गर्भा। रक्षत्वसौमाध्वनियज्ञकल्पः स्वदृष्टयोनिधरो वराह। रामोद्रिकूटेष्वतविप्रवासे सलक्ष्मणो व्यात् भरताग्रजोऽस्मान्। मामुग्रधर्मात्खिलात् प्रमादान् नारायणः पातु नरस्य हासात्। दत्तस्य त्वयोगाद्दतयोगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारो वतु कामदेवा ध्ययशीर्षा मां प्रतिदेवहीलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मो हरिर्मां निर्यात्तशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञस्य लोकात् वताञ्जनान्ता बलो गणात् क्रोधवशादहीन्द्रः
द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कल्किः कलिकालमलात् प्रपातु धर्मावनायोरुतिकृत्वतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्त शक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादुनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिक्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिरुसैन्यमासु कक्षं तथा वात सखो हुताशः गदेश निस्पर्शन विस्फुङ्गलिङ्गे निस्पिण्ढि निस्पिण्ड्यजित प्रियासि कूष्माण्डवैनायक यक्षरक्षो भूताग्रहान् चूर्णय चूर्णयारीन् त्वं यातु धाना प्रमथत् प्रीतमात्रे पिशाच विप्रग्रह घोरदृष्टीन् नरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनो हृदयानि कम्पयन् त्वं तिक्मधारा शिवरारिसैन्या मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्माञ्छतचन्द्रछादय द्विषामघोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृभ्यो दृष्टेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपका गरुडो भगवान् स्तोभस्संयोगमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरिर्नामा रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पालसद्भूषणा तथा हि भगवान्नेवा वस्तुतः सदसच्चयत् सत्येन नेनः सर्वे यान्तु नाशमुपद्रवा तथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वे स्वरूपैर्नः सदा सर्वत्र सर्वगः विदुक्षुः दिक्षुर्ध्वमध्यसमन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापय लोकभयं स्वनेन स्वतेजसाग्रस्तमसस्ततेजा मघवन्निदमाख्यातं वर्म नारायणात्मकं विजेष्यस्याञ्जसा येन दंसितो सूरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्प्रेत् सद्यः
साधसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कैर्चिता इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोषामरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा जयो चित्ररथहस्त्रेभिर्वृतो यत्र द्विजक्षयः गगनान्यपतः सद्यः स्वविमानो ह्यवाक्षिरः सवाल्खिल्यवचनाद्दस्तीन्यादाय विस्मितः प्रासप्राचीः सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं तमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेसुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या भुभुजे श्रियम् भगवस्तन्ममाख्याहि वर्म नारायणात्मकम् तथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनाः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासु मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्निह्यद्भय आगते पादयोर्जानुरोर्उर्वोरुदरेरित्थुरसि मुखी शिरस्यानुपूर्वात् ओङ्कारादिनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादयकारान्ता मङ्गुल्यङ्गुष्टपर्वसु न्यसेद्ध्रियम् ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रूर्मध्ये णकारं शिखया दिशेत् विकारं नेतयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विधिध्यान मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे धरादिचर्मासिगदेषु चापा पाषाण्डधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्समूर्तिर्यादोर्गणेभ्यो वरुणस्य पाशात् स्थलेषु मायापटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वट्व्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः
विमुञ्चतु यस्य महाट्टहासं दिशो विनेदुर्न्यपतस्य गर्भा रक्षत्वसौमाध्वनियज्ञकल्पः स्वदृष्टयोनिधरो वराह रामोद्रिकूटेष्वतविप्रवासे स लक्ष्मणो व्यात् भरताग्रजोऽस्मान् मामुग्रधर्मात्खिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्य त्वयोगाद्दतयोगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा ध्ययशीर्षा मां प्रतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मो हरिर्मां निर्यात्तशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञस्य लोकात् वताञ्जनान्ता बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तुपाखण्डगणप्रमादात् कल्किः कलिकालमलात् प्रपातु धर्मावनायोरुतिकृत्वतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपहरान्ने मधुग्रदन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादुनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिक्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिरुसैन्यमासु कक्षं तथा वातसखो हुताशः गदेशनिस्पर्शन विस्फुङ्गलिङ्गे निष्पिण्ढि निष्पिण्ड्यजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूताग्रहान् चूर्णय चूर्णयारीन् त्वं यातु धाना प्रमथत् प्रीतमात्रे पिशाच विप्रग्रह घोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनो निर्हृदयानि कम्पयन् त्वं तिक्मधारासि वरारिसैन्या मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्माञ्छतचन्द्रछादय द्विषामघोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृभ्यो दृष्टेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपका गरुडो भगवान् स्तोभस्संयोगमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरिर्नामा रूपयानायुधानि नः
बुद्धीन्द्रियमनः प्राणान् पान्तु पालसद्भूषणा। तथा हि भगवान्नेवा वस्तुतः सदसच्चयत् सत्येन नेनः सर्वे यान्तु नाशमुपद्रवा। तथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वे स्वरूपेर्नः सदा सर्वत्र सर्वगः। विदुक्षुः दिक्षुर्ध्वमध्यसमन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापय लोकभयं स्वनेन स्वतेजसाग्रस्तमसस्ततेजा। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्याञ्जसा येन दंसितो सूरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साधसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कैर्चिता। इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोषामरुधन्वने। तस्योपरि विमानेन गन्धर्वपतिरेकदा जयो चित्ररथहस्त्रेभिर्वृतो यत्र द्विजक्षयः। गगनान्यपतत्सद्यः स्वविमानो ह्यवाक्षिरः सवाल्खिल्यवचनाद्दस्तेन्यादाय विस्मितः। प्रासप्राचीः सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं तमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या भुभुजे श्रियम्। भगवस्तन्ममाख्याहि वर्मनारायणात्मकम् तथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासु मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्मा सन्निह्यद्भय आगते पादयोर्जानुरोरुर्वोरुदरेरित्थुरसि मुखे शिरस्यानुपूर्वात् ओङ्कारादिनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादयकारान्ता मङ्गुल्यङ्गुष्ठपर्वसु। न्यसेद्ध्रियम् ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रूर्मध्ये
णकारं शिखया दिशेत् विकारं एतयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत् ॐ हरिर्विधिध्यान मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे धरादिचर्मासिगदेषु चापा पाषाणदधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्समूर्तिर्यादोर्गणेभ्यो वरुणस्य पाशात् स्थलेषु मायापटुवामनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वट्व्याजिमुखादिषु प्रभुः पायान् नृसिंहो सुरयूथपारिः विमुञ्चतु यस्य महाट्टहासं दिशो विनेदुर्न्यपतस्य गर्भा रक्षत्वसौमाध्वनियज्ञकल्पः स्वदृष्टयोनिधरो वराह रामोद्रिकूटेष्वतविप्रवासे सलक्ष्मणो व्यात् भरताग्रजोऽस्मान् मामुग्रधर्मात्खिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्य त्वयोगाद्दतयोगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा ध्ययशीर्षा मां प्रतिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मो हरिर्मां निर्यात्तशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञस्य लोकात् वताञ्जनान्ता बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तुपाखण्डगणप्रमादात् कल्किः कलिकालमलात् प्रपातु धर्मावनायोरुतिकृत्वतारः मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपहरान्ये मधुग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादुनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिक्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिरुसैन्यमासु कक्षं तथा वात सखो हुताशः गदेश निस्पर्श न विस्फुङ्गलिङ्गे निष्पिण्ढिजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूताग्रहान् चूर्णय चूर्णयारीन् त्वं यातु धाना प्रमथत् प्रीतमात्रे
पिशाच विप्रग्रह घोरदृष्टीन् नरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनो निर्हृदयानि कम्पयन् त्वं तिक्मधारासि वरारिसैन्या मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्माञ्छतचन्द्रछादया द्विषामघोनां हर पापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृभ्यो दृष्टेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपका गरुडो भगवान् स्तोभस्संयोगमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरिर्नामा रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षद्भूषणा तथा हि भगवान्नेवा वस्तुतः सदसच्चयत् सत्येन नेनः सर्वे यान्तु नाशमुपद्रवा तथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वेश्वरूपैर्नः सदा सर्वत्र सर्वगः विदुक्षुः दिक्षुर्ध्वमध्यसमन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापय लोकभयं स्वनेन स्वतेजसाग्रस्तमसस्ततेजा मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्यस्याञ्जसा येन दंसितो सूरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्प्रेत् सद्यः साधसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कैर्चिता इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोषामरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा जयो चित्ररथहस्त्रेभिर्वृतो यत्र द्विजक्षयः गगनान्यपतः स्वविमानो ह्यवाक्षिरः सवाल्खिल्यवचनादस्तीन्यादाय विस्मितः प्रासप्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यैदं शृणुयात् काले यो धारयति चादृतः तं तमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या भुभुजे श्रियम् भगवस्तन्ममाख्याहि वर्मनारायणात्मकं तथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे
श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासु मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्निह्यद्भय आगते पादयोर्जानुरोरुर्वोरुदरे धित्थुरसि मुखी शिरस्यानुपूर्वात् ओङ्कारादिनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादयकारान्ता मङ्गुल्यङ्गुष्टपर्वसु न्यसेद्ध्रियम् ओङ्कारं विकारमनुमूर्धनि सकारं तु भ्रूर्मध्ये णकारं शिखया दिशेत्। विकारं नेतयोर्युञ्जान् नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिर्मिमं मन्त्रमुदाहरेत्। ॐ हरिर्विधिध्यानं मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पदगेन्द्रपृष्ठे धरादिचर्मासि गदेषु चापा पाषाण्डधानोष्टगुणोष्टबाहु जलेषु मां रक्षतु मत्समूर्तिर्यादोर्गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायाबटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वट्व्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयूथपारिः विमुञ्चतु यस्य महाट्टहासं दिशो विनेदुर्न्यपतस्य गर्भा। रक्षत्वसौमाध्वनियज्ञकल्पः स्वदृष्टयोनिधरो वराः रामोद्रिकूटेष्वतविप्रवासे सलक्ष्मणो व्यात् भरताग्रजोऽस्मान् मामुग्रधर्मात्खिलात् प्रमादान् नारायणः पातु नरस्य हासात्। दत्तस्य त्वयोगाद्दतयोगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवा ध्ययशीर्षा मां प्रतिदेवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कुर्मो हरिर्मां निर्यात्तशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञस्य लोकात् वताञ्जनान्ता बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तुपाखण्डगणप्रमादात् कल्किः कलिकालमलात् प्रपातु धर्मावनायोरुतिकृत्वतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गवमात्तवेणुः। नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः।
देवोपहरान्ने मधुग्रदन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उतार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादुनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिक्मनेमि भ्रमत्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिरुसैन्यमासु कक्षं तथा वात सखो हुताशः गदेश निस्पर्श न विस्फुङ्गलिङ्गे निस्पिण्ढि निस्पिण्ड्यजित प्रियाशी कूष्माण्डवैनायक यक्षरक्षो भूताग्रहान् चूर्णय चूर्णयारीन् त्वं यातु धाना प्रमथत् प्रीतमात्रे पिशाच विप्रग्रह घोरदृष्टीन् नरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनो हृदयानि कम्पयन् त्वं तिक्मधारासि वरारिसैन्या मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्माञ्छतचन्द्रछादया द्विषामघोनां हर पापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृभ्यो दृष्टेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रतीपता गरुडो भगवान् स्तोभस्संयोगमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्षेणः स्वनामभिः सर्वापद्भ्यो हरिर्नामा रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पालसद्भूषणा तथा हि भगवान्नेवा वस्तुतः सदसच्चयत् सत्येन नेनः सर्वे यान्तु नाशमुपद्रवा तथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वे स्वरूपैर्नः सदा सर्वत्र सर्वगः विदुक्षुः दिक्षुर्ध्वमध्यसमन्ता दन्तर्बहिर्भगवान् नारसिंहः प्रहापय लोकभयं स्वनेन स्वतेजसाग्रस्तमसस्ततेजा मघवन्निदमाख्यातं वर्मनारायणात्मकम् विजेष्यस्याञ्जसा येन दंसितो सूरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृत् सद्यः साधसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कैर्चिता इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहोषा मरुधन्वने तस्योपरि विमानेन गन्धर्वपतिरेकदा जयो चित्ररथः स्त्रीभिर्
वृतो यत्र द्विजक्षयः गगनान्यपतः सद्यः स्वविमानो ह्यवाक्षिरः सवाल्खिल्यवचनादस्तीन्यादाय विस्मितः प्रासप्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं तमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्।